कर्म ब्रह्मोद्भवं विद्धि कर्म ब्रह्मोद्भवं विद्धि कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् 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 तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् नित्यं यज्ञे प्रतिष्ठितम् नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रम् एवं प्रवर्तितं चक्रम् एवं प्रवर्तितं चक्रम् नानुवर्तयतीह यः नानुवर्तयतीह यः नानुवर्तयतीह यः अघायुरिन्द्रियारामो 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 मोघं पार्थ स जीवति मोघं पार्थ स जीवति मोघं पार्थ स जीवति।